हरि ओम श्री गुरुभ्यो नमः। श्री सीतालक्ष्मणभरतशत्रुघ्नसमेत श्रीरामचन्द्रस्वामिने नमो नमः। श्रीमद्वाल्मीकिरामायणं सुन्दरकाण्डं चतुर्विंशः राक्षसी तर्जनम्। ततः सीतामुपागम्य राक्षस्यो विगृहाननाः परुषं परुषा नार्या ऊजुस्त्वां वाक्यमप्रियं किं त्वमन्तःपुरे सीते सर्वभूतमनोहरे महार्घशयनोपेते न वासमनुमन्यसे मानुषी मानुषस्यैव भार्या त्वं बहुमन्यसे प्रत्याहारमनो रामन्नैवं जादु भविष्यसि त्रैलोक्यवसुभोक्तारं रावणं राक्षसेश्वरम् भर्तारमुपसङ्गम्य विहरस्व यथा सुखं मानुषी मानुषं तं तो राममिच्छसि शोभने राज्याद्भ्रष्टसमिद्धार्थं विक्लवं त्वमनन्दिरे राक्षसीनां वधस्यत्वा सीता पद्मनिभेक्षणा नेत्राभ्याम् अश्रुपूर्णाभ्याम् इदं वचनमब्रवीत् यदिदं लोकविद्युष्टम् उदाहारथसंगदाः नैदन्मनसि वाक्यं मे किल्बिषं प्रतिपादिवः न मानुषी राक्षसस्य भार्या भवितुमर्हति कामं खादत मां सर्वा न करिष्यामि वो वचः दीनो वा राजहीनो वा यो मे भर्ता स मे गुरुः तं नित्यमनुरक्तास्मि यथा सूर्यं सुवर्चला यथा सजी महाभागा शक्रं समनुतिष्ठति अरुन्धती वसिष्ठं च रोहिणी शशिनं यथा लोपामुद्रा यथा गस्त्यं सुकन्या च्यवनं यथा सावित्री सत्यवन्तं च कपिलं श्रीमती यथा सौदासं मदयन्ती वा केशिनी सागरं यथा नैषधं दमयन्ती वा भैमी पदिमनुव्रता तदाहमिक्ष्वाकुवरं रामं पदिमनुव्रता सीताया वचनं श्रुत्वा राक्षस्य क्रोधमूर्छिताः भर्सयन्ति स्म पुरुषैर्वाक्ये रावणचोदिताः अवलीनः स निर्वाक्यो हनुमान् शिंशुपादु मे सीतां सन्दर्जयन्तीस्ता राक्षसीरशृणोत्कविः तामभिक्रम्य संक्रुद्धा वेपमानां समन्ददः वृषं संलिलिहुर्दीप्तान् प्रलम्बान् दशनच्छतान् ऊजुश्च परमक्रुद्धाः प्रगृह्याशु परश्वथान् नेयमर्हति भर्तारं रावणं राक्षसाधिपं सम्भस्यमाना भीमाभिः राक्षसीभिर्वरानना सा बाष्पमुपमार्जन्ती शिंशुवां तामुपामगत् ततस्तां शिंशुवां सीता राक्षसीभिः समावृताम् अभिगम्य विशालाक्षी तस्थो शोकपरिप्लुदा तां कृशां दीनवदनां मलिनाम्बरधारिणीं भर्सयां चक्रिरे शीलां राक्षस्यस्तथा समन्ततः ततस्तां विनतां राक्षसी भीमदर्शनाम् आब्रवीकुपिता कराला निर्नदोदरी सीते पर्याप्तमेतावत् भर्तुस्नेहो निदर्शितः सर्वत्राधिकृतं भद्रे व्यसनायोपकल्पते परितुष्टास्मि भद्रं ते मानुषस्ते कृतो विधिः ममापि तु वचपथ्यं ब्रुवन्द्या कुरु मैथिली रावणं भज भर्तारं सर्वरक्षसां विक्रान्तं रूपवन्तं च सुरेशमिव वासवं दक्षिणं त्यागशीलं च सर्वस्य प्रियवादिनं मानुषं कृपणं रामं त्यक्त्वा रावणमाश्रया दिव्याङ्गरागा वैदेही दिव्याभरणभूषिता
अद्य प्रभृति सर्वेषां लोकानामीश्वरी भव। अग्ने स्वाहा यथा देवी सजीवेन्द्रस्य शोभने। किं ते रामेण वैदेही कृपणेन गदायुषाम्। एतदुक्तं च मे वाक्यं यदि त्वं न करिष्यसि अस्मिन् मुहूर्ते सर्वास्त्वां भक्षयिष्यामहे वयम्। अन्याद् विकटा नामा लम्बमानपयोधरा अब्रवीत् कुपिता सीतां मुष्टिमुद्यम्य गर्जति। बहून्यप्रतिरूपाणि वचनानि सुदुर्मदे अनुक्रोशान् मृदुत्वाच्च सोढानि तव मैथिली। न च न कुरुषे वाक्यम् इदं कालपुरस्कृतम् आनिदासि समुद्रस्य पारमन्येर्दुरासदम्। रावणान्तःपुरं घोरं प्रविष्टा चासि मैथिली। आलमश्रु निपातेन त्यज शोकमनर्थकम् भज प्रीतिं प्रहर्षं च त्यजेतां नित्यदैन्यताम्। सीते राक्षसराजेन सह क्रीडा यथा सुखम् जानासि हि यथा वीरो श्रीणां यौवनमध्रुवम्। यावन्न ते व्यतिक्रामेद् तावत् सुखमवाप्नुहि। उद्यानानि च रम्याणि पर्वतोपवनानि च सह राक्षसराजेन चरात्वं मदिरेक्षणे। स्त्रीसहस्राणि ते सप्तवशे स्थास्यन्ति सुन्दरीम् उत्पाट्यवादे हृदयं भक्षयिष्यामि मैथिली। यदि मे व्याहृतं वाक्यं न यथावत्करिष्यसि ततश्चण्डोदरी नामां राक्षसी क्रूरदर्शना। भ्रामयन्ती महच्छूलम् इदं वचनमब्रवीत्। इमां हरिणलोलाक्षीं त्रासोत्कम्पिपयोधरां रावणेन हृदां दृष्ट्वा दौर्हृदो मे महानुभूत्। यकृत्प्रीहमथोत्पीडं हृदयं च सबन्धनम् अन्त्राण्यपि तथा शेषं खादेयमिति मे मतिः। ततस्तु प्रहसा नाम राक्षसी वाक्यमुब्रवीत्। कण्ठमस्या नृशंसाय पीडयामः किमास्यति निवेद्यतां ततो राज्ञे मानुषी सा मृतेरिह। नात्र कश्चन सन्देहः खादतीति स वक्ष्यति। ततस्त्वाचामुखी राम नाम राक्षसी वाक्यमब्रवीत्। विशस्येमां तदा सर्वाः समान् कुरुतः पीलुगान् विभजामा ततः सर्वा विवादो मे न रोचते। प्रेयमानीयतां क्षिप्रं देह्यमुच्चावचं बभो। ततः शूर्पणखा नाम राक्षसी वाक्यमब्रवीत्। अजामुख्या यदुक्तं हि तदेव मम रोचते। सुरा चानीयतां क्षिप्रं सर्वशोकविनाशिनी मानुषं मांसमास्वाद्य नृत्यामोदनिगुम्भिराम्। एवं सम्भ्रस्यमाना सा सीता सुरसुतोपमाम् राक्षसीभिर्विरूपाभिर्धैर्यमुत्सिज्य चारुदत्। इति श्रीमद् रामायणे सुन्दरकाण्डे चतुर्विंशः सर्गः। हरे राम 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 हरे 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 कृष्ण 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 हरे हरे। सर्वं श्रीकृष्णार्पणमस्तु।